శ్రీమద్ భగవద్గీత ఏడు వందల శ్లోకాలు పూర్తయిన తర్వాత ఫలశ్రుతి చెప్పాలని చెప్తున్నాను గీతా పుణ్య ప్రయత్ పుమాన్ విష్ణు పదమవాయశాదివర్జి గీత్యయన శీల ప్రాణాయామ పర नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनम् पुंसाम् जलस्नानन्दिने दिने दिने सकृद्गीताम्भसि स्नानम् संसारमलनाशनम् गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयम् पद्मनाभस्य मुखपद्माद् विनिसृता भारतामृत सर्वस्वम् विष्णोर्वक्त्राद्विनिःसृतम् गीता गङ्गोदकम् पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दोग्धा पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रम् देवकीपुत्र गीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि देवस्य सेवा त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय सर्वे जना सुखिनो भवन्तु समस्त सन्मङ्गलानि सन्तु असतो मा सद्गमया तमसो मा ज्योतिर्गमय मृत्योर्मा मृतङ्गमया ॐ शान्तिः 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 शान्ति